योनिमुद्रातिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनगाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका आबालगोपविदिता सर्वानुलङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे श्रीललितासहस्रनामस्तोत्रं सम्पूर्णम्।